नमस्सर्वेभ्यः। लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतम्। आरम्भं कुर्मः। येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। अकुहविसर्जनीयानां कण्ठः इचुयशानां तालु ऋटुरषाणां मूर्धा लुतुलसानां दन्ताः उपध्मानीयानाम् ओष्ठौ ञमगणनानां नासिका च एदैतोः कण्ठतालु ओदौतोः कण्ठोष्ठं वकारस्य दन्तोष्ठं जिह्वामूलीयस्य जिह्वामूलं नासिकानुस्वारस्य यत्नः द्विधा आभ्यन्तरः बाह्यश्च आभ्यन्तरप्रयत्नः पञ्चधा स्पृष्ट ईषत्स्पृष्ट ईषद्विवृत विवृत संवृत भेदात् तत्र स्पृष्टं प्रयतनं स्पर्शानाम् ईषत्स्पृष्टम् अन्तस्थानाम् ईषद्विवृतम् ऊष्मणाम् विवृतं स्वराणां ह्रस्वस्य अवर्णस्य प्रयोगे संवृतं प्रक्रियादशायान्तु विवृतमेव बाह्यप्रयत्नस्तु एकादशधा विवारः संवारः श्वासः नादः घोषः अघोषः अल्पप्राणः महाप्राणः उदात्तः अनुदात्तः स्वरितश्चेते खरः विवाराः श्वासाः अघोषाश्च हशः संवाराः नादाः घोषाश्च वर्गाणां प्रथम तृतीय पंचमाः यणश्च अल्पप्राणाः वर्गाणां द्वितीय चतुर्थौ शलश्च महाप्राणाः कादयो मावसानाः स्पर्शाः यणः अन्तस्थाः शलः ऊष्माणः अचः स्वराः ख ख इति कखाभ्यां प्राग् अर्धविसर्गसदृशः जिह्वामूलीयः प फ इति पफाभ्यां प्राक् अर्धविसर्गसदृशः उपध्मानीयः अम् अह इति अचः परौ अनुस्वारविसर्गौ। एतावता तु एताः सर्वाः पङ्क्तयः भवद्भिः अवगन्तव्याः। एतत् सर्वं स्थानानां विषये प्रयत्नानां च विषये अस्माभिः पठितमस्ति। अतः आदौ खण्डत्रये अस्मिन् अध्याये आदौ वर्णोत्पत्तिस्थानानि आभ्यन्तरप्रयत्नाः ततश्च बाह्यप्रयत्नाः अधीताः। एते त्रयः एव अंशाः प्रत्येकं वर्णस्य ऐडेण्टिटि इव भवन्ति। कमपि वर्णं वयं स्वीकुर्मः तदा स्थानं किम्, आभ्यन्तरप्रयत्नः कः, बाह्यप्रयत्नः कः इति ज्ञातव्यं भवति। कानि स्थानानि, केषां वर्णानां किं स्थानम् इति ज्ञातम् अकुहविसर्जनीयानां कण्ठः इत्यादिभिः। आभ्यन्तरप्रयत्नः पञ्चधा भवति। तत्र वर्गीयव्यञ्जनानां स्पृष्टप्रयत्नः, अन्तस्थानाम् ईषत्स्पृष्टः यरलव, श ष स ह इत्येतेषाम् ईषद्विवृतः प्रयत्नः, सर्वेषां स्वराणां विवृतप्रयत्नः। तत्र कश्चित् विशेषः ह्रस्वस्य अवर्णस्य प्रयोगे संवृतप्रयत्नः इति। ततश्च बाह्यप्रयत्नाः अपि सन्ति। स्वराणां विषये बाह्यप्रयत्नाः पूर्वमेव अधीताः। उच्चैरुदात्तः, नीचैरनुदात्तः, समाहारस्वरितः इति। व्यञ्जनानां विषये तत्र विवार श्वास अघोषाः खर् वर्णाः भवन्ति। संवार नादघोषाः हश्वर्णाः भवन्ति। पुनश्च वर्गाणां प्रथम तृतीय पञ्चमाः अल्पप्राणाः, द्वितीय चतुर्थौ महाप्राणाः। अवर्गीयव्यञ्जनेषु श ष स ह इति चत्वारः महाप्राणाः, यरलव इति चत्वारः अल्पप्राणाः इति व्यवस्था अस्माभिः ज्ञाता।
एतत् सर्वमपि अग्रिमखण्डस्य पीठिकारूपेण सवर्णसंज्ञा इत्युच्यते। वस्तुतः लघुसिद्धान्तकौमुदीं पश्यामः चेत् आदौ सवर्णसंज्ञा सूत्रम् उक्त्वा तदनन्तरं तत्र स्थानं प्रयत्नः इत्युच्यते। अतः तदनन्तरम् एतेषां विवरणं मूलग्रन्थे दृश्यते। प्रसङ्गवशात् अस्माभिः पूर्वं तेषां विषये ज्ञात्वा इदानीं सवर्णसंज्ञा विषये ज्ञायते। तत्र प्रायः सर्वेषां प्रश्नानां मया एक्सेल् शीट् मध्ये उत्तरं दत्तमस्ति, अतः पश्यन्तु। इतोपि प्रश्नाः सन्ति चेत् अग्रे प्रष्टुमर्हन्ति। सवर्णसंज्ञा इदं संज्ञाप्रकरणम् इति पुनः स्मरामः, यतोहि अस्मिन् अध्याये कापि संज्ञा एतावत्पर्यन्तं नैव अधीता। संज्ञाप्रकरणमस्ति, तत्र अग्रिमं संज्ञासूत्रमस्ति तुल्यास्य प्रयत्नं सवर्णम् इति। लघुसिद्धान्तकौमुद्यां दशमं सूत्रम्, अष्टाध्याय्यां तु प्रथमाध्याये प्रथमपादे नवमं सूत्रम् इदं भवति, तुल्यास्य प्रयत्नं सवर्णम् इति। अनुवृत्तिः नास्ति, सूत्रं स्वयं पूर्णमेव अस्ति। तत्र तुल्य आस्य प्रयत्नं सवर्णम् इति छेदः। किमुच्यते, कः अर्थः सूत्रस्य इति चेत्, ताल्वादिस्थानम् आभ्यन्तरप्रयत्नः च इति एतद्द्वयं यस्य येन तुल्यं तत् मिथः सवर्णसंज्ञं स्यात् इति सूत्रार्थः दत्तः अस्ति। कः अर्थः? तुल्य आस्य प्रयत्न इति पदत्रयमस्ति तत्र। सवर्णम् इति संज्ञा। किं सवर्णं भवति? तुल्य आस्य प्रयत्नम्। तुल्यं नाम समानम् इत्यर्थः। किं समानम्? आस्यं प्रयत्नः। आस्यम् इत्यस्य मुखम् इत्यर्थः। अत्र तु मुखे भवं नाम स्थानम् इत्यर्थः स्वीक्रियते। मुखे कण्ठः, तालु, मूर्धा, दन्ताः, ओष्ठौ इत्यादीनि यानि स्थानानि सन्ति तानि अत्र आस्य शब्देन उच्यन्ते। आस्यं प्रयत्नः, तत्रापि अयं प्रयत्नः आभ्यन्तरप्रयत्नः एव स्वीक्रियते, न तु बाह्यप्रयत्नः। कथं ज्ञायते? व्याख्यानैः ज्ञायते। विशिष्य अत्र प्रकृष्टः यत्नः प्रयत्नः इत्युक्त्वा तत्र आभ्यन्तरप्रयत्नानामेव स्वीकारः करणीयः इति भाष्यादिषु सर्वत्र स्पष्टमस्ति। अतः स्थानम् आभ्यन्तरप्रयत्नः यस्य येन तुल्यं। यदा तुल्यं समानम् इति वदामः तत्र द्वयं भवेत्। द्वौ यत्र स्तः तत्रैव समानं वा न वा इति द्रष्टुं शक्यते। अतः वर्णद्वयं स्वीकुर्मः। इकारः अस्ति, ईकारः अस्ति। एषः ह्रस्वः, सः दीर्घः। तत्र स्थानं किम्? उभयोः स्थानं तालु। प्रयत्नः कः? आभ्यन्तरप्रयत्नः इति चेत् विवृतः प्रयत्नः। अतः स्थानं प्रयत्नः यस्य येन तुल्यम्। इकारस्य ईकारेण तुल्यम्, ईकारस्य इकारेण तुल्यम्। इट् इस् अ टू-वे रिलेशन्। अतः परस्परं सवर्णसंज्ञं भवति। इकारः ईकारस्य सवर्णः, ईकारः इकारस्य सवर्णः इति ज्ञायते। तदेव अत्र ताल्वादिस्थानम् आभ्यन्तरप्रयत्नः च। सो एतानि स्थानानि प्रयत्नाश्च इति एतद्द्वयम् उभयम् अपि यस्य येन तुल्यम्। यस्य येन तुल्यं नाम यस्य वर्णस्य इकारस्य येन वर्णेन अपरेण वर्णेन वर्णद्वयं भवति। उभयोः वर्णयोः अत्र तुल्यत्वम् अस्ति चेत् मिथः। मिथः इत्युक्ते परस्परम्, ईच अदर् इत्यर्थः। अतः परस्परं सवर्णसंज्ञा भवति।
केवलम् एकं वर्णं स्वीकृत्य अयं सवर्णः वा इति प्रष्टुं न शक्यते। किमर्थम्? इट् इस् अ कम्पारिसन् वित् अनदर् लेटर्। सो इकारः सवर्णः वा? आम्, ईकारस्य सवर्णः अकारस्य सवर्णः न। अतः सवर्णसंज्ञा द्विनिष्ठा भवति, परस्परं सावर्ण्यं भवति। सो ययोः द्वयोः वर्णयोः मुखस्थित उच्चारणस्थानम् आभ्यन्तरप्रयत्नश्च समाने स्तः, तयोः सवर्णसंज्ञा भवति। अत्र सवर्णम् इति नपुंसकलिङ्गे अस्ति, किन्तु सवर्णः इति पुल्लिङ्गे अपि प्रयोगः अस्माभिः क्रियते। सामान्यतः तुल्ये आस्य प्रयत्ने यस्य तत् वर्णयुग्मं सवर्णम् इत्येवं तत्र बहुव्रीहि समासः अस्ति, अतः तुल्यास्य प्रयत्नं सवर्णम् इत्युच्यते। किन्तु सामान्यव्यवहारे इकारस्य ईकारः सवर्णः, वर्णानां व्यवहारः यदा अस्माभिः क्रियते सामान्येन पुल्लिङ्गे क्रियते, अतः सवर्णः इत्युच्यते। कानिचन उदाहरणानि पश्यामः। उभयोः तुल्यत्वं सवर्णसंज्ञायाम् अपेक्ष्यते। केवलस्य एकस्य अंशस्य सामान्यम् अस्ति चेत्, साधारण्यम् अस्ति चेत् सवर्णसंज्ञा न भवति। यथा अकारः हकारः, उभयोः स्थानसाम्यम् अस्ति, उभयोः स्थानं कण्ठः, किन्तु प्रयत्नः भिन्नः। अकारस्य विवृतप्रयत्नः हकारस्य ईषद्विवृतः प्रयत्नः, तर्हि तत्र सवर्णसंज्ञा नास्ति। असवर्णः, न सवर्णः असवर्णः इत्युच्यते। अतः अकारस्य हकारः सवर्णः न भवति। अत्र अकारस्य ऋकारस्य च पश्यामः चेत् तत्र प्रयत्नः समानः अस्ति, उभयोः विवृतप्रयत्नः। अकारः अत्र व्याकरणदशायां प्रक्रियादशायां तु विवृतः एव स्वीकरणीयः, अतः अकारस्य विवृतप्रयत्नः ऋकारस्यापि विवृतप्रयत्नः, किन्तु स्थानभेदः अस्ति। अकारस्य स्थानं कण्ठः, ऋकारस्य स्थानं मूर्धा, अतः परस्परं सावर्ण्यं नास्ति। So both of them should match, the asya and the abhyantara prayatna. If it is a partial match, there is no savarna samjna. अकारस्य आकारस्य उभयोः कण्ठः स्थानं विवृतः प्रयत्नः, अतः सवर्णसंज्ञा अस्ति इति स्वीक्रियते। तर्हि के सवर्णाः भवन्ति इति दर्शनात् पूर्वम् अत्र एकं वार्तिकम् अस्ति। प्रायः लघुसिद्धान्तकौमुद्याम् अस्माभिः दृश्यमानं प्रथमम् इदं वार्तिकम् अस्ति। ऋ लृ वर्णयोः मिथः सावर्ण्यं वाच्यम् इति वार्तिकम्। यथा अस्माभिः पीठिकाभागे अधीतं, वार्तिकैः अपि नियमाः उच्यन्ते व्याकरणस्य। वार्तिककारेण यदुच्यते तदपि प्रमाणत्वेन अङ्गीक्रियते एव। अत्र सूत्रकारेण उक्तमस्ति तुल्य आस्य प्रयत्नं सवर्णम् इति, किन्तु ऋकारं लकारं च पश्यामः चेत् तत्र ऋकारस्य स्थानमस्ति मूर्धा, लकारस्य स्थानमस्ति दन्ताः। प्रयत्ने साम्यमस्ति, किन्तु स्थानं भिन्नमस्ति, अतः वस्तुतः अत्र सावर्ण्यं न भवति सूत्रानुगुणम्। तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रमेव पश्यामः चेत् अत्र सवर्णसंज्ञा न सिद्ध्यति, किन्तु तत्र वार्तिककारेण विशिष्य उच्यते ऋ लृ वर्णयोः ऋकारस्य लकारस्य च मिथः नाम परस्परं सावर्ण्यं वाच्यम्। वाच्यं वक्तव्यम् इत्यादि शब्दाः वार्तिकेषु सामान्यतः दृश्यन्ते। सो मस्ट बी टोल्ड इत्यर्थः, तत्र अर्थविशेषः नास्ति, किन्तु सामान्यतः वार्तिकेषु वाच्यं वक्तव्यम् उपसंख्यानम् इत्येते त्रयः शब्दाः योजिताः दृश्यन्ते। वृत्तिग्रन्थेषु यदा वार्तिकाः उच्यन्ते तदा एवं तेषां पदानां योजनं कदाचित् भवति।
ऋ लृ वर्णयोः ऋकारस्य लकारस्य च परस्परं सावर्ण्यं वाच्यम् इति उक्तत्वात् ऋकार लकारयोरपि स्थानभेदे सत्यपि सावर्ण्यम् अस्ति इति अङ्गीक्रियते। वस्तुतः अत्र पश्यन्ति चेत् पूर्वमपि मया उक्तं ऋकारे रेफस्य अंशः अस्ति, लकारे लकारस्य अंशः अस्ति, स्वरांशः अपि अस्ति। स्वरांशस्य अत्र प्राधान्यं, सः स्वरांशः वस्तुतः उभयोः वर्णयोः समानः, अत एव तेषां सावर्ण्यं सहजतया सिद्ध्यत्येव। तदेव विशिष्य वार्तिककारेण उच्यते। तत्र व्यञ्जनांशः यः अस्ति ऋकारः लकारः, तत्कारणेनैव तत्र स्थाने भेदः भवति। वस्तुतः प्रधानः स्वरांशः उ इति यः अस्ति सः समानः, अतः तयोः सावर्ण्यम् अस्ति। ऋकार लकारयोः परस्परं सावर्ण्यम् अस्ति। अनेन वार्तिकेनैव तयोः सावर्ण्यं विधीयते। अतः ऋकारस्य 18 भेदाः, एतत् वयं जानीमः। ऋ इत्यत्र ह्रस्वस्य 6, दीर्घस्य 6 एवं प्लुतस्य 6 प्रभेदाः सन्ति। लकारस्य 12 प्रभेदाः सन्ति। ह्रस्वस्य 6, प्लुतस्य 6, सर्वे अपि परस्पराणां सवर्णाः भवन्ति। So all types of ऋकार and all types of लकार are savarnas of each other because of this vartika. तर्हि इदानीं सवर्णसंज्ञा केषां भवति? प्रत्येकं स्वरस्य सर्वे भेदाः परस्परं सवर्णसंज्ञां प्राप्नुवन्ति. So any swara, all the types together. यथा अकारस्य 18 भेदाः सन्ति चेत् सर्वेषां परस्परं सावर्ण्यम् अस्ति। एवं इकारस्य 18, उकारस्य 18 परस्परं सावर्ण्यं भवति। तत्र ह्रस्वः दीर्घः प्लुतः इति कालभेदः अस्ति चेदपि सवर्णसंज्ञा भवत्येव। तेन सवर्णसंज्ञायाः बाधः नास्ति। कण्ठः स्थानं विवृतः प्रयत्नः, अतः ह्रस्वः दीर्घः ह्रस्वः प्लुतः सर्वेषां सावर्ण्यं भवति। उदात्त अनुदात्त स्वरितानामपि सवर्णबाधकत्वं नास्ति। ते तु बाह्यप्रयत्नाः एव, न तु आभ्यन्तरप्रयत्नाः। अतः स्वरितः उकारः अनुदात्तः दीर्घः ऊकारः चेदपि सवर्णसंज्ञा भवत्येव। स्थानम् आभ्यन्तरप्रयत्नः इति अंशद्वयम् एव परिगणनीयम्। अन्ये अंशाः सवर्णसंज्ञायां न परिगणनीयाः। They do not matter for savarna samya. So whether it is udatta anudatta swarita or hrasva dirgha pluta or anunasika nanunasika, tatra savarna samya tu asti eva sarvesham api. भिन्न स्वराः चेत् यथा अकारः उकारः चेत् तत्र सवर्ण संज्ञा न भवति। किमर्थं? तत्र स्थानभेदः अस्ति। कण्ठः स्थानम् ओष्ठौ स्थानम् इति स्थानभेदः अस्ति इत्यतः परस्परं सावर्ण्यं न भवति। एवमेव व्यञ्जनेषु पश्यामः चेत् सर्वे वर्गीयाः, नाम वर्गीयव्यञ्जनानि यानि सन्ति परस्पराणां सवर्णाः सन्ति। प्रत्येकं वर्गे 5 वर्णाः ये भवन्ति तेषां परस्परं सावर्ण्यं भवति। भिन्नवर्गीयाः, यथा कवर्गस्य कश्चित् वर्णः टवर्गस्य कश्चित् वर्णः, तयोः परस्परं सावर्ण्यं न भवति। सो चकारः छकारः उभयोः स्थानं तालु, उभयोः आभ्यन्तरप्रयत्नः स्पृष्टः, अतः सवर्णसंज्ञा अस्ति। डकारः णकारः, तत्रापि सवर्णसंज्ञा अस्ति। भिन्नः वर्गः चेत् यथा भकारः घकारः, तत्र स्थानभेदात् सवर्णसंज्ञा न भवति। अत्र प्रायः प्रश्नः भवति, कथम् अत्र सावर्ण्यं? नकारस्य स्थानं किं? न्यमगणनानां नासिका च इत्युक्तं। तर्हि नासिका स्थानभेदः अस्ति किल इति स्यात्। सवर्णग्रहणे तत्र बहु विचिन्त्य एव महर्षिणा पाणिनिना आस्य शब्दः प्रयुक्तः।
आस्यं नाम मुखम्, आस्ये भवम् आस्यम् इत्यनेन मुखे यत् स्थानं तेषामेव साम्यम् अपेक्ष्यते। नासिकायाः विषये अत्र सवर्णसंज्ञायाम् अपेक्षा नास्ति इति बोधयितुमेव तुल्यस्थानप्रयत्नम् इति नोक्तं महर्षिणा। तुल्य आस्य प्रयत्नम्, अत एव आस्ये यत् स्थानं कण्ठः तालु मूर्धा दन्ताः ओष्ठौ इति तेषाम् एव परिगणनं कर्तव्यम्। वर्गपञ्चमानां वा अथवा स्वरेषु ये अनुनासिकस्वराः तेषां वा परस्परं सावर्ण्यं भवत्येव। So the nasika portion of any letter does not impede savarna samya, because for savarna samya we are only considering the sthana which is within the mouth, not the nasika. Vishishya अत एव क ख ग घ ङ इत्युक्ते ङकारः चतुर्णामपि सवर्णः एव। एवं सर्वत्र वर्गपञ्चमाः अपि सवर्णाः, स्वरेषु अपि सर्वे प्रभेदाः परस्परं सवर्णाः भवन्ति। यण् य व ल तत्रापि वयं जानीमः प्रभेदद्वयमस्ति, अनुनासिकः अननुनासिकः। तेषां सावर्ण्यम् अस्ति वा? अस्त्येव। तत्रापि तालु स्थानम् ईषत् स्पृष्टम् आभ्यन्तरप्रयत्नः। सो आस्यं तालु एव, अतः परस्परं सावर्ण्यम् अस्ति। य व ल एतेषां परस्परं सावर्ण्यम्, अर्थात् अनुनासिकस्य वकारस्य निरनुनासिकस्य वकारस्य च परस्परं सावर्ण्यम् अस्ति। यकारः इकारः इति स्वीकुर्मः चेत् तत्र सावर्ण्यं न भवति। किमर्थं? स्थानं समानं किन्तु प्रयत्नः भिन्नः। So for savarna samya, the only thing that to be considered is the sthana within the mouth, which is asyam, and the abhyantara prayatna. Any other additional attributes do not take part in savarna samya. तेषाम् उपयोगः अन्यत्र अन्यत्र भवति। किमर्थं तत्सर्वम् उक्तम् इति चेत् तेषाम् उपयोगः अन्यत्र भवति, सवर्णसंज्ञायां तेषाम् उपयोगः न भवति इत्यर्थः। ऋकारलकारयोस्तु यद्यपि आस्य प्रयत्न तुल्यत्वं नास्ति, तथापि विशिष्य वार्तिकेन उक्तम् इत्यतः सावर्ण्यम् अस्ति। अन्तिमः विषयः अत्र एकारः ऐकारः ओकारः औकारः एतेषां सावर्ण्यम् अस्ति वा? यतोहि सामान्यतः पश्यामः चेत् तत्र अस्ति कण्ठतालु स्थानं विवृतः प्रयत्नः इति। एवम् ओकार औकारयोः कण्ठोष्ठं स्थानं विवृतः प्रयत्नः इति। तथापि परस्परं सावर्ण्यं नास्ति इत्येव सिद्धान्तः। कथं सावर्ण्यं नास्ति इत्यतः भिन्नरीत्या तत्र व्याकरणग्रन्थेषु चर्चा प्रचलति। तत्र भट्टोजिदीक्षितैः सिद्धान्तकौमुद्यामपि उच्यते। अत्र सा एव पङ्क्तिः अत्र वरदराजेन उक्ता अस्ति। एकार ऐ औच् इति पृथक् सूत्रकरणसामर्थ्यात्। तत्र किमुच्यते? यदि एकार ऐकारयोः परस्परं सावर्ण्यं स्यात्, so taking a hypothetical position that ekara and aikara are savarnas of each other, यदि एकार ऐकारयोः परस्परं सावर्ण्यम् अस्ति तर्हि ऐ औच् इति पृथक् माहेश्वरसूत्रस्य अपेक्षा एव नास्ति इत्युच्यते। किमर्थं? यथा अकारः यः माहेश्वरसूत्रे अस्ति, एकम् अकारम् उक्त्वा तस्य सर्वे सवर्णाः तत्र गृह्यन्ते। वयम् अग्रिमखण्डे पश्यामः सवर्णग्रहणम् इत्यस्ति। यदा अ इ उण् इत्यत्र एकः अकारः उच्यते, सः सर्वान् सवर्णान् गृह्णाति इति नियमः अस्ति।
अग्रिमखण्डे एव वयं पश्यामः। एवं तत्र इकारः एकः उच्यते, सः सर्वेषां सवर्णानां ग्रहणं करोति। उकारः करोति, ऋकारः करोति। यद्यपि लकारः ऋकारस्य सवर्णः, तत्र विशिष्य तस्य भेदः अस्ति इति बोधयितुं तत्र पृथक् उपदेशः कृतः अस्ति। ए ओ ऐ औ इत्यत्र तु यदि ऐकारः औकारश्च एकार ओकारयोः सवर्णौ भवतः तर्हि केवलम् ए ओङ् इत्येव उक्त्वा तत्र एकारेण सर्वेषां द्वादशानाम् एकाराणाम् एवं द्वादश ऐकाराणां सर्वेषामपि ग्रहणं सम्भवति। एवम् ओकारेण सर्वेषाम् ओ औ ग्रहणं सम्भवति। तर्हि पृथक् सूत्रं करणीयं नास्ति इति पृथक् सूत्रकरण सामर्थ्यात् विशिष्य ऐ औच् इति पृथक् सूत्रं कृत्वा बोधितवान् महेश्वरः इत्यतः एव तेषां सावर्ण्यं नास्ति इति एकः अंशः। अत्र वस्तुतः बहवः अंशाः सन्ति, प्रौढग्रन्थेषु बहुधा तत्र चर्चा कृता अस्ति। यथा मया गतवर्गेपि एकवारम् उक्तं, वस्तुतः अत्र प्रयत्नसाम्यं नास्ति इत्यपि भाष्ये क्वचित् उच्यते। विवृततरः ऐकारः, विवृततरः औकारः, the extent of vivrita between these differs, because of which they are not exactly tulya prayatna, अतः सावर्ण्यं नास्ति इत्यपि उच्यते। एवञ्च एकार ऐकारयोः परस्परं सावर्ण्यं नास्ति, ओकार औकारयोरपि परस्परं सावर्ण्यं नास्ति। तर्हि तत्र अन्ते अस्ति, कोष्ठकं दृष्ट्वा पुनः पृष्ठतः गच्छामः। तत्र सवर्णसंज्ञा के परस्परं सवर्णाः भवन्ति। संवृतः यः अकारः, प्रयोगे संवृतः अकारः भवति, तस्य कोऽपि सवर्णः नास्ति। इट इज एन इंडिपेंडेंट लेटर। देयर आर नो सवर्णास् एज इन no savarnas other than the hrasva akara, किन्तु वस्तुतः तत्रापि षट् भवन्त्येव। मया तत् परिवर्तनीयम्। तत्र केवलं षट् ह्रस्व अकाराः ये सन्ति ते परस्परं सवर्णाः भवन्ति। So please add that so that it is यः ह्रस्वः संवृतः अकारः अस्ति तस्यैव सवर्णसंज्ञा भवति। अन्येषां न भवति। किन्तु प्रक्रियादशायां वस्तुतः प्रयोगे सवर्णसंज्ञायाः उपयोगः नास्ति। Even though they would be savarnas of each other, we don't use the savarnasamnya in prayoga. सवर्णसंज्ञा इति यदा पाणिनीय व्याकरणे संज्ञा दीयते तस्य प्रयोगः तु व्याकरणे एव क्रियते। व्याकरणात् बहिः तस्य प्रयोजनं नास्ति। You can say they are savarnas of each other, किन्तु तेन प्रयोजनं न भवति। प्रक्रियादशायां तु ये अष्टादश अकाराः ते सर्वे परस्परं सवर्णाः भवन्ति। अष्टादश इकाराः अपि सवर्णाः भवन्ति। ऋ ल वर्णयोः मिथः सावर्ण्यं वाच्यम् इति वार्तिके उक्तत्वात् 30 सवर्णाः भवन्ति। All 30, 18 of Rikara and 12 of Likara are savarnas of each other. उकारस्य अष्टादश परस्परं सवर्णाः। ये ऐ ओ औ इत्यत्र 12 12 एव। So you cannot add them to make 24. तत्र ऐ औच् इति पृथक् सूत्रारम्भ सामर्थ्यात् तत्र परस्परं सावर्ण्यं नास्ति इति अङ्गीक्रियते। व्यञ्जनेषु वर्गस्य प्रत्येकं वर्गस्य पञ्चवर्णाः अपि परस्परं सवर्णाः। क ख ग घ ङ ककारस्य एते चत्वारः सर्वे परस्परं सावर्ण्यम् अस्ति। एवं पञ्चसु वर्गेषु अपि सावर्ण्यम्। य यकारस्य अनुनासिक यकारस्य सावर्ण्यम् अस्ति। ल ल व व एतेषां द्वयोः परस्परं सावर्ण्यम् अस्ति।
रेफस्य ह श ष स तेषां च सवर्णाः न सन्ति. There are no savarnas for these 5 letters. Okay, so now these lines, एताः पङ्क्तयः याः अस्माभिः मौखिकाभ्यासे दृष्टाः ताः पङ्क्तयः अत्र सन्ति. So if we actually go to the Laghu Siddhanta Kaumudi, if you look at your notebook now, so tatra kim bhavati adau तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रं दीयते. तदनन्तरं तद् सूत्रस्य अर्थम् उक्त्वा ततः स्थानानां विषये प्रयत्नानां विषये तत्र उच्यते. अस्तु, मुखनासिका वचनोनुनासिकः इति पर्यन्तमपि अस्माभिः गत अध्याये दृष्टम्. अस्य अध्यायस्य आरम्भः अत्र तुल्यास्य प्रयत्नं सवर्णम्. अत्र आदौ एव किमुच्यते, सूत्रं दीयते. ताल्वादिस्थानम् आभ्यन्तरप्रयत्नश्च इति एतद्वयं यस्य येन तुल्यं तन्मिथः सवर्णसंज्ञं स्यात् इति सूत्रार्थः. कः अर्थः? ययोः द्वयोः वर्णयोः स्थानम् आभ्यन्तरप्रयत्नः समानं भवति, तस्य परस्परं सवर्णसंज्ञा भवति इति सूत्रस्य अर्थः. तत्र वार्तिकमस्ति ऋ ल वर्णयोः मिथः सावर्ण्यं वाच्यम्. ऋकार लकारयोः परस्परं सावर्ण्यं विशिष्य वक्तव्यम् इति वार्तिकम्. इदानीम् एतत् सूत्रं ज्ञातव्यं चेत् स्थानं नाम किम्, आभ्यन्तरप्रयत्नः कः इति संशयः भवति. तदर्थम् इदानीम् अकुहविसर्जनीयानां कण्ठः इत्यादिभिः स्थानानि उच्यन्ते. यत्नः द्विधा, यत्नः द्वेधा भवति, आभ्यन्तरः बाह्यः. आद्यः नाम आभ्यन्तरः पञ्चविधः. कस्य कस्य किं भवति, बाह्यप्रयत्नस्तु एकादशधा इति सर्वे अंशाः तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रस्य अङ्गतया लघुसिद्धान्तकौमुद्याम् उक्तमस्ति. अम् अह इति अचः परौ अनुस्वारविसर्गौ. Okay. अत्र प्रश्नाः सन्ति चेत् पृच्छन्तु. अत्र सवर्णसंज्ञायाः विषये एव अद्य ज्ञातम्. अग्रिमः खण्डः अपि वस्तुतः पठनीयः, यत्र सवर्णग्रहणम् इत्युच्यते. अद्य प्रश्नाः कति सन्ति इति दृष्ट्वा अग्रे गन्तुं शक्यं वा? अवर्णः इति किमर्थम् उच्यते, न वर्णः अवर्णः वा इति? तत्र नै समासः न. यथा कारः इति उच्यते, अकारः इकारः उकारः, तथैव अवर्णः इवर्णः उवर्णः इत्यपि प्रयोगः दृश्यते व्याकरणे. अ इति वर्णः अवर्णः इत्यर्थः. तन्मिथः, तत् मिथः, मिथः नाम परस्परम् इत्यर्थः. So those two letters which have the same sthana and same prayatna are savarnas of each other. Mithaha ityasya each other itvi अर्थः. रेफलकारयोः परस्परं सावर्ण्यम् अस्ति वा? क्षम्यतां, लकारवकारयोः परस्परं सावर्ण्यम् अस्ति वा इति प्रश्नः. लकारस्य स्थानमस्ति दन्ताः, वकारस्य तु दन्तोष्ठं. साम्यं नास्ति. Both of them are asyam, nama sthanas within the mouth, and they are not equal. So partial similarity is not considered within the mouth. Lakara vakarayoho parasparam savarnyam nasti.
ताल्वादिस्थानम् इति किमर्थमुच्यते, कण्ठादिस्थानम् इति किमर्थं नोच्यते? तत्र यथा उक्तं तत्र कण्ठः वस्तुतः सर्वेषां वर्णानाम् उच्चारणे प्रयुक्तः भवति, विशिष्टं स्थानं तु तालु भवति इत्यतः सामान्यतः व्याकरणग्रन्थेषु वृत्तिग्रन्थेषु यदा अर्थः दीयते तालु इत्यस्य ग्रहणं क्रियते, बिकास् इट्स् ए डिफरेन्शिएटर्। कण्ठः स्थानम् अकारादीनाम् इति वदामः चेत् तत्र कण्ठं विना अन्येषाम् अपेक्षा नास्ति इत्येव अर्थः, किन्तु कण्ठः सर्वेषां वर्णानाम् उच्चारणे कण्ठस्य पात्रम् अस्ति, because air has to come through the kantha and the kantha is involved in the pronunciation of all letters. So to specify that the different sthanas are to be considered, they take talu and not kantha. Can't hear. I don't know whether others have a problem. Is it? Shruyate va? सकारस्य अनुनासिकसकारस्य सावर्ण्यम् अस्ति वा इति केनचित् पृष्टम्। अनुनासिकसकारः नास्ति, देयर इज नो अनुनासिकसकार। या व ल एतेषाम् एव अनुनासिकभेदः अस्ति, अन्येषाम् अनुनासिकभेदः नास्ति। किमर्थं रेफस्य हकारस्य सवर्णः नास्ति? किमर्थं नास्ति इति प्रष्टव्यं। Varnas are different by nature. They do not, there are no other letters which have the same attributes as these with regard to sthana and abhyantara prayatna. अस्तु, पुनः एकवारं संक्षेपेण वदामि। बहूनाम् अत्र बहुषु विषयेषु भ्रमः अस्ति इति भाति, किन्तु गृहं गत्वा पुनरपि एकवारं शृण्वन्तु। There is nothing difficult about it. So we are just defining a property called savarna. Savarnam iti samjna व्याकरणशास्त्रे दीयते। किमर्थं दीयते इति चेत् अग्रे सन्धिषु उच्यते, यथा अकस्सवर्णे दीर्घः इत्युक्ते सवर्णे परे किमपि कार्यं भवति। कदाचित् तु असवर्णे परे किमपि भवति इत्युच्यते। पूर्वसवर्णः इत्युच्यते, परसवर्णः इत्युच्यते। एवञ्च व्याकरणे सवर्णसंज्ञाम् आश्रित्य बहुत्र कार्याणि क्रियन्ते। सन्धिः भवति, अन्यानि कार्याणि भवन्ति। तर्हि परस्परं सावर्ण्यम् अस्ति वा न वा इति कथं जानीमः? तस्य स्थानं ज्ञातव्यम्, आभ्यन्तरप्रयत्नः ज्ञातव्यः। वयमिदानीं सर्वेषां वर्णानां स्थानमपि जानीमः, आभ्यन्तरप्रयत्नमपि जानीमः। तत्र परस्परं वयं तुलनां कुर्मः चेत् उभयं समानम् अस्ति चेत् सावर्ण्यम् अस्ति, उभयं समानं नास्ति चेत् सावर्ण्यं नास्ति इति सामान्य नियमः। There are only 3 exceptions to the general rule. So first let us understand the general rule. The general rule says if both sthana, when I say sthana, I mean within the mouth. So the first rule is forget the nasika. नासिकायाः विषये चिन्ता मास्तु। नासिकां विहाय स्थानम् आभ्यन्तरप्रयत्नः समानम् अस्ति वा इति द्रष्टव्यम्। समानम् अस्ति चेत् तयोः वर्णयोः परस्परं सावर्ण्यं भवति। समानं नास्ति चेत् तयोः परस्परं सावर्ण्यं न भवति। सः एव नियमः तुल्यास्य प्रयत्नं सवर्णम् इत्यनेन दीयते। So that is the only rule for all these. If you apply that, you will get it. पकारस्य मकारस्य च सावर्ण्यम् अस्ति वा? किं स्थानम्? उभयोः ओष्ठौ स्थानम्, उभयोः स्पृष्टः प्रयत्नः, आभ्यन्तरप्रयत्नः, अतः सावर्ण्यम् अस्ति। बकार मकारयोः अस्ति वा? अस्ति। For each pair, if you ask, are they savarnas? You just put 2 ticks. Check the sthana, check the savarna. If they are both matching, you say they are savarnas. If any one is not matching, we say they are not savarnas. Tavaneva niyamaha. Tatra exception अपवादभूतं त्रयमेव अस्ति। किं तत् त्रयम् इति चेत् प्रथमम् अस्ति ऋकारः लकारः।
अत्र पश्यामः चेत् ऋकारलकारयोः स्थानभेदः अस्ति। अतः तुल्यास्य प्रयत्नं सवर्णम् इत्यनेन सावर्ण्यं न प्राप्नोति, किन्तु विशिष्य वार्तिकम् अस्ति इत्यतः एतेषां सावर्ण्यम् अस्ति इति स्वीक्रियते. So this is an exception where they should not have been savarnas going strictly by the rule, but they are given savarnya because of the special vartika. The other exception is A, I and O, औ. वस्तुतः एकार ऐकारयोः अथवा ओकार औकारयोः विषये पश्यामः चेत् स्थानम् एदैतोः कण्ठतालु इत्यनेन स्थानं समानमस्ति, ओदौतोः कण्ठोष्ठम् इत्यनेन स्थानं समानमस्ति, विवृतः प्रयत्नः इति स्वीक्रियते चेत् वस्तुतः सावर्ण्यं प्राप्नोति, किन्तु तत्र भिन्नैः कारणैः तत्र सवर्णसंज्ञा नास्ति इति उच्यते। तत्र कौमुद्यां दत्तं तु ऐ औच् इति पृथक् सूत्रकरणसामर्थ्यात् ए ओङ् इति पृथक् कृत्वा पुनः ऐ औच् इति विशिष्य सूत्रं कृत्वा तत्र ऐकारः औकारः उच्यते, तेनैव सावर्ण्यं नास्ति इति ज्ञायते. इट् इस् एन् इन्डैरेक्ट् इन्फरेन्स्. इट् इस् नाट् डिरेक्ट्ली टोल्ड इन् द सूत्र. But because they are separately called out, if they were savarnas, they could have been taken by A and O. He could have just said A ong and we could have extended that to all savarnas. ऐकारस्यापि ग्रहणं भवति, औकारस्यापि ग्रहणं भवति इत्यतः पृथक् सूत्रं करणीयं नास्ति. तथापि विशिष्य प्रयत्नेन ऐ औच् इति सूत्रं कृतम् इत्यतः तत्र सावर्ण्यं नास्ति इति एकः अंशः. सूक्ष्मदृष्ट्या पश्यामः चेत् तत्र प्रयत्नभेदः अस्ति इत्यतः अपि सावर्ण्यं न भवति. किं वा कारणं भवतु, तयोः सावर्ण्यं नास्ति इति सिद्धान्तः इदानीम् अवगन्तव्यः. कथं नास्ति इत्यादि विषये बहुत्र उच्यते. काशिकायां महाभाष्ये इत्यादिषु दीर्घा चर्चा भवति. अस्मिन् स्तरे तु नापेक्ष्यते. परस्परं सावर्ण्यं नास्ति इत्येतावद् अवगन्तव्यम्. So we have to know the general rule says तुल्यास्य प्रयत्नं सवर्णम्, अपवादः ऋकारलकारयोः सावर्ण्यं भवति, एकार ऐकारयोः सावर्ण्यं नास्ति, ओकार औकारयोः सावर्ण्यं नास्ति. Everything else is just an extension of तुल्यास्य प्रयत्नं सवर्णम्. वक्तव्यमेव नास्ति किमपि. यकार यकारयोः किमर्थं सावर्ण्यम्? उभयोः स्थानं तालु, उभयोः ईषत् स्पृष्टः प्रयत्नः, अतः सावर्ण्यं भवति. वर्गीय सर्वेषां कवर्गीय व्यञ्जनानां किमर्थं सावर्ण्यं भवति? सर्वेषां कण्ठः स्थानं, सर्वेषां स्पृष्टः प्रयत्नः, अतः सावर्ण्यं भवति इति एतावदेव अत्र टेक् होम् अस्ति. पुनः यदा वयम् अग्रे सन्धीन् प्रविशामः तत्र स्पष्टं भवति किमर्थं सवर्णसंज्ञा दत्ता अस्ति, कुत्र तस्य उपयोगः भवति इति. अस्तु, इदानीं अभ्यासं कुर्मः. अभ्यासं कुर्वन्ति चेत् निश्चयेन तत्र स्पष्टता भवति. यदि प्रश्नाः सन्ति चिन्ता मास्तु, अग्रिमवर्गे पुनः पुनरावर्तनं कृत्वा प्रश्नानाम् उत्तराणि अपि वक्ष्यामि. इदानीं प्रथमः अभ्यासः परस्परं सावर्ण्यम् अस्ति वा न वा इति वक्तव्यम्. ये वक्तुम् इच्छन्ति हस्तम् उन्नयन्तु. मुग्धा कौलौकर् भगिनी. नमस्ते. एषः कः वर्णः? एकं क्षणम्. एषः कः वर्णः? स्वरः ह्रस्वः. न, कः वर्णः एषः? ह्रस्वः, अनुदात्तः, इकारः. एषः प्लुतः, नास्तिकः, ईकारः.
अनुनासिकः इकारः। हा, परस्परं सावरण्यम् अस्ति वा? अस्ति। विवृतः प्रयत्नः स्थानं कण्ठं। स्थानं कण्ठं कण्ठः न, इकारस्य तालु। तालु, इचुयशानां तालु इति उभयोः स्थानं तालु प्रयत्नः विवृतः, अतः सावर्ण्यम् अस्ति। सावर्ण्यम् अस्ति. These two letters are not the same. Savarnya does not mean they are the same. Savarnyam iti bhinnam. एव वर्णः इत्युक्ते वर्णः समानः इति न। धन्यवादः। ओके, हाँ, धन्यवादः। So savarnyam is not the same, okay, and not even similar. Don't use a different term for savarna. Savarna is savarna. It is a specific technical term. It does not mean they are similar or same. Don't use any translations because they are just savarnas of each other. एषः भिन्नः वर्णः, अनुदात्तः ह्रस्वः अननुनासिकः इकारः। एषः प्लुतः उदात्तः अनुनासिकः इकारः। भिन्नं वर्णं किन्तु परस्परं सावर्ण्यम् अस्ति इत्येव वक्तव्यम्। अग्रे राघवेन्द्र महोदय। क्षम्यतां, हाँ, मम एव पृष्टं किल? आम्, अस्तु अस्तु। प्रथमं वर्णमस्ति त, वर्गीयविभक्तमस्ति। द्वितीयवर्णमस्ति ल, अन्तःस्थः नास्ति, सवर्णं नास्ति। स्थान तु दन्तः उभयोरपि, किन्तु प्रयत्नः, आभ्यन्तरप्रयत्नः भिन्नः। स्पृष्टम् ईषत्स्पृष्टम्। सम्यक्। अत्र स्थानसाम्यम् अस्ति, उभयोः स्थानं दन्ताः, किन्तु प्रयत्नः, आभ्यन्तरप्रयत्नः भिन्नः। तकारस्य स्पृष्टप्रयत्नः, लकारस्य ईषत्स्पृष्टप्रयत्नः, अतः सावर्ण्यं नास्ति। तकारस्य लकारः सवर्णः न, लकारस्य तकारः सवर्णः न। अग्रिमम् सरिता भगिनी। आम्, लकारः लकारः अत्र ईषत् स्पृष्टः प्रयत्नः दन्तः अपि तत्र अनुनासिकत्वस्य अथवा अनुनासिकत्वेन प्रयोजनं नास्ति। यदि सावर्ण्यम् अस्ति चेत् तत्र प्रयोजनं नास्ति चेत् सवर्णवर्णः अस्ति, सवर्णवर्णः अस्ति, सावर्ण्यम् अस्ति, यतोहि उभयोः स्थानं दन्ताः, प्रयत्नः ईषत् स्पृष्टः। यद्यपि अनुनासिकलकारस्य नासिका अपि आधिक्येन अस्ति, आस्यं न, मुखगतस्थानं न इत्यतः तस्य विषये चिन्ता न करणीया। यू कैन फुल्ली इग्नोर ऑल चंद्रबिंदुस् फॉर सवर्णसंज्ञा। सवर्णसंज्ञा निर्णयार्थम् अनुनासिकत्वस्य विषये चिन्तनीयं नास्ति। स्थानं दन्ताः, प्रयत्नः ईषत् स्पृष्टः इत्यतः परस्परं सावर्ण्यम् अस्ति। एक एव अभ्यासः, किञ्चित् विचिन्त्य अन्यविधम् अभ्यासं पश्यामः, किन्तु आदौ एतदेव चिन्तनीयम्। अस्तु, तर्हि अद्यतनवर्गः अत्र समाप्यते। प्रश्नाः इतोपि बहवः सन्ति, अहं दृष्ट्वा उत्तराणि दास्यामि।
येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। धन्यवादाः। भानुवासरे अभ्यासवर्गः भविष्यति।